ओ न खलु तदा वा तद्वा अस्तु एकं क्षणं श्लोकः कुत्र गतः विषष्टि तमः श्लोक पूर्वं किल अयमेव श्लोकः किल अस्तु अहं पठामि एकवारं यः कोऽपि वा मत्साकम् अनुपठन्तु अहं पठामि महोदय अवश्यम् अवश्यं प्रारभ्यते न खलु विघ्नभयेन नीचैः प्रारभ्यते न खलु विघ्नभयैः नीचैः प्रारभ्यते न खलु विघ्नभयेन नीचैः प्रारभ्यते न खलु विघ्नभयेन नीचैः प्रारभ्य विघ्नविहता विरमन्ति मध्याः प्रारब्ध विघ्नविहता विरमन्ति मध्याः प्रारभ्य विघ्नविहता विरमन्ति मध्याः प्रारभ्य विघ्नविहता विरमन्ति मध्याः विघ्नैः पुनः पुनरपि प्रतिहन्यमानाः विघ्नैः पुनः पुनरपि प्रतिहन्यमानाः विघ्नैः पुनः पुनरपि प्रतिहन्यमानाः विघ्नैः पुनः पुनरपि प्रतिहन्यमानाः उत्तमगुणान् परित्यजन्ति प्रारब्धमुत्तमगुणान् परित्यजन्ति प्रारब्धमुत्तमगुणान् परित्यजन्ति प्रारब्धमुत्तमगुणान् परित्यजन्ति अस्तु अत्र कति क्रियापदानि सन्ति परित्यजन्ति कति परित्यजन्ति आम् and maybe प्रारभ्यते तृतीयं विरमन्ति विरमन्ति तृतीयमुक्ते विरमन्ति जनाः अस्तु इदानीं तर्हि कति वाक्यानि अभूवन् त्रीणि वाक्यानि प्रत्येकस्यापि वाक्यस्य अन्वयकरणं शक्यते वा अन्वयः नाम तत्र पङ्क्तिद्वयम् अथवा वाक्यद्वयम् एतेन कर्तुं शक्यते वा इति मत्प्रश्नः आं महोदय प्रथमं वाक्यं किं भवति अहं प्रयत्नं करोमि महोदय अवश्यं करोतु भगिनी अवश्यं विघ्नभयेन नीचाः कार्यं न प्रारभते प्रारभ्यते नीचैः न प्रारभ्यते पुनरपि प्रारब्ध विघ्नेहतिमन्यमानात् विरमन्ति मध्याः द्वितीय अन्यजनाः अन्य किञ्चित् जनाः विघ्नभयैः प्रतिहन्यमानात् ते मध्ये कार्यं त्यजन्ति मध्ये इति वाक्यमस्ति वा इति शब्दः अस्ति वा मध्ये अस्ति खलु मध्याः इति सन्ति इति शब्दः अस्ति मध्याः विरमन्ति कदा प्रारब्ध विघ्नविहता विरमन्ति मध्याः प्रारब्ध विघ्नविहता विरमन्ति मध्याः प्रारब्ध कार्याणि विघ्नैः प्रतिहन्यमानात् विरमन्ति विघ्नविहता कुत्र गतम्
विघ्नविहता यत्नः अत्यद्भुतः अस्ति, समीचीनः अस्ति क्रमः। मध्याः प्रारब्धकार्यान् विघ्नाविहता विरमन्ति। तृतीयं वाक्यं। तृतीयं वाक्यं विघ्नैः पुनः पुनरपि प्रतिहन्यमाना प्रारब्धम् उत्तमगुणाः न परित्यजन्ति। अत्यद्भुतम्, अत्यन्तं समीचीनम्, एकोऽपि दोषः अत्र नास्ति। अतः किमिति? तृतीयवाक्ये दोषः नास्ति, द्वितीयवाक्ये बहु दोषानि आसन्। परिपूर्णतया चिन्तनीयं चेत् तत्र भवत्या दोषः कृतः यद्यपि तत्सर्वमपि समीकृतं किल? आम्, प्रयत्नं कृतवती। यत्नः सर्वदा करणीयः, सः विशेषः अत्र। अस्तु वा? इदानीम् अत्र चिन्तयामि। प्रथमं नाम नीचैः विघ्नभयेन न प्रारभ्यते खलु, प्रथमं वाक्यं। द्वितीयं वाक्यं मध्याः प्रारभ्य विघ्नविहताः विरमन्ति। तृतीयं वाक्यमस्ति विघ्नैः पुनः पुनरपि प्रतिहन्यमानाः प्रारब्धम् उत्तमगुणाः न परित्यजन्ति इति तत्र तृतीयं वाक्यम्। इदानीम् अत्र विशेषः अस्माभिः अवगन्तव्यः। संस्कृतस्य इदमेव विशेषः, इदमेव वैशिष्ट्यं यत् बहुत्र तत् क्रियावाचकशब्दान् पश्यामः एव। अत्र क्रियावाचकशब्दाः कति सन्ति इति एकवारं पश्यन्तु। प्रारभ्यते इति शब्दः अस्ति, विघ्नम् इति शब्दः अस्ति, भयम् इति शब्दः अस्ति, प्रारभ्य विघ्नविहताः विरमन्ति इति शब्दः। तद्विहाय प्रतिहन्यमानाः परित्यजन्ति इति एते सर्वेपि शब्दाः क्रियासूचकशब्दाः सन्ति। अतः अस्माभिः भाषायाः स्वरूपम् अवगन्तव्यम्। भाषायाम् अत्यधिकतया क्रियाः भवन्ति संस्कृतभाषायाम् अथवा भारतीयभाषासु। कथं नाम? सर्वत्रापि अस्मिन्नेव श्लोके यदि पश्यामश्चेत् न किमिति अदोषं कुर्वन् अस्मि चेत् 1 2 3 4 5 6 7 क्रियासूचकशब्दाः सन्ति। यद् रिपीटेशन्स् अस्ति तत्सर्वमपि विहाय तत्सर्वमपि परित्यज्य प्रारभ्यते, विघ्न, भय, विरमन्ति, विहताः, प्रतिहन्यमानाः, परित्यजन्ति इति एते सर्वेपि 7 शब्दाः अपि तावत् क्रियासूचकशब्दाः एव। तर्हि सर्वत्रापि क्रियासूचकशब्दाः सन्ति चेत् तत्र एक्टिविटी कथं वर्तते इति अस्माभिः अवश्यं द्रष्टव्यम्। श्लोकेषु सर्वदा अत्यधिकतया क्रिया वर्तते अस्माकम्। अतः यदि क्रियापदं दृश्यते चेत् तत्र वाक्यमेकम् अस्ति एव, प्रथमः विचारः। द्वितीयः विचारः, तत्र व्याकरणसम्बद्धम् यदि पश्यामश्चेत् तत्र किमपि अन्यधातुविचारकशब्दः अस्ति चेत् सोऽपि विचारः अस्माभिः परिगणनीयः। उदाहरणार्थम् अत्र प्रारभ्यते इति शब्दः अस्ति। अतः सामान्यक्रमः कः नाम, प्रथमं प्रत्येकस्यापि शब्दस्य रूपम् अस्माभिः ज्ञातव्यम्। तद् कुरुडुपाठः इति कथयामः किल, तथैव कर्तव्यं सर्वेषामपि शब्दानां। यदस्ति यद् जानीमः तदवश्यं वदामः एव। उदाहरणार्थम् अहम् अस्मिन् श्लोके अस्मि, प्रारभ्यते न खलु विघ्नभयेन नीचैः, न कोऽपि अस्य श्लोकस्य अर्थं जानाति इति चिन्तयामः। यदि अहम् अग्रे गच्छामि इति चिन्तयन्तु, अत्र किमपि आगतं, क्षुत्क्षामोऽपि जलाकृशोऽपि शिथिलप्रायोऽपि कष्टान्दशामापन्नोऽपि विपन्नदीदितिर्वि प्राणेश गच्छत्स्वपि मत्तेभेन्द्र विभिन्नकुम्भपिशत ग्रासैकबद्धस्पृहः किं चीर्णं तृणमत्यमानवताम् अग्रेसरः केसरी इति शब्दः तत्र भवेत्।
अय्यो राम एतादृशः महान् श्लोकः अस्ति किल इति दुःखं अनुभवन्तः इति उपविशामः चेत् किमपि तत् सिद्ध्यति। येषु केषां शब्दानां रूपमहं जानामि, उदाहरणार्थं कष्टां द्वितीयाविभक्ति एकवचनं स्त्रीलिङ्ग, दशां द्वितीयाविभक्ति एकवचनं स्त्रीलिङ्ग, अग्रे किमस्ति प्राणेषु सप्तमी विभक्ति बहुवचनं पुल्लिङ्ग अथवा स्त्रीलिङ्ग किमपि तथा। तदनन्तरं किमस्ति मत्ते भेन्द्र विभिन्न कुम्भविशद ग्रासैकबद्धस्पृहः प्रायः पुल्लिङ्गशब्दः अस्ति। किं नपुंसकलिङ्ग प्रथमाविभक्ति एकवचनं जीर्णं, जीर्णम् इति नपुंसकलिङ्ग अथवा पुल्लिङ्ग द्वितीयाविभक्ति अथवा नपुंसकलिङ्ग प्रथमाविभक्ति स्यात्। तृणं तृणम् अत्र नपुंसकलिङ्ग अथवा तथा। एवं यस्य कस्यापि वा श्लोकः भवतु, मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् इति तत्र वर्तते। सर्वत्रापि द्वितीयाविभक्तिरेव अस्ति, अत्र नपुंसकलिङ्ग प्रथमाविभक्तिः स्यात्। मुदाकरात्तमोदकम् अत्र मोदकम् इति शब्दः आगतः। अस्तु, सदा विमुक्तिसाधकं साधकं द्वितीयाविभक्तिः अत्र नपुंसकलिङ्ग चिन्तनीयम्। कलाधरावतंसकं द्वितीयाविभक्ति पुनः अथवा प्रथमाविभक्तिः। विलासिलोकरक्षकं, रक्षकः इति शब्दः अस्ति, अतः तद् द्वितीयाविभक्तिरेव स्यादिति प्रत्येकस्मिन्नपि श्लोके यत्र यत्र शक्यते तत्र तत्र प्रयत्नः करणीयः। यदि अस्माभिः विष्णुसहस्रनामस्तोत्रस्य तदादिभागः वर्तते किल, प्रार्थनारूपं किमपि, व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे शुकदातं तपोनिधिं व्यासाय विष्णुरूपाय इति भवति चेत् व्यासाय तत् रूपं किं चतुर्थीविभक्तिः, विष्णुरूपाय चतुर्थीविभक्तिः। एवं प्रत्येकस्यापि श्लोकस्य यावत् शक्यं शब्दानां विग्रहं शब्दानां रूपं यदि वयं चिन्तयामश्चेत् यस्य कस्यापि वा श्लोकस्य भवतु, अस्माकं तु मनसि इदं रूपम् अत्र अस्ति, एतस्य श्लोकस्य एतान् शब्दान् अहम् अवगन्तुं शक्नोमि इति तत्र बालपाठः। तदनन्तरम् अस्माभिः व्याकरणरीत्या तस्य अध्ययनं क्रियते चेत् यस्य कस्यापि वा श्लोकस्य अर्थावगमनं कष्टं न भवति। उदाहरणार्थम् अस्मिन् श्लोके पश्यामश्चेत् प्रारभ्यते न खलु विघ्नभयेन नीचैः। प्रारभ्यते वयं जानीमः लट्लकार प्रथमपुरुष एकवचनम्। एतद् आत्मनेपदी वा उत कर्मणि वा? यः कोऽपि वा वदति वा? कर्मणि प्रारभ्यते यते या प्लस्ते यते, अतः कर्मणि एव अस्ति। न इति अव्ययं वयं जानीमः, खलु इत्यपि अव्ययं। विघ्नभयेन तत्र रूपं किं स्यात्? विघ्नभयः, विघ्नभयं तेन तृतीयाविभक्तिः अस्ति तत्र। नीचैः पुनः तृतीयाविभक्ति बहुवचनं। यदि संस्कृतभाषायाम् अस्माकं तत् होल्ड् अस्ति चेत् एतस्य परिवर्तनं कर्तुं शक्यते। तथा नास्ति चेत् इतोपि वयम् अभ्यासं कुर्वन्तः स्मः, अस्माकं तावत् नास्ति चिन्तनम् इति भवति चेत् चिन्ता मास्तु, चिन्ता न करणीयं, परन्तु तस्य परिहारः कथमिति चिन्तनीयम्। इदानीं नीचैः इत्यस्य तृतीयाविभक्ति बहुवचनम् इत्यस्ति, अतः तस्य अर्थः कः भवति कन्नडभाषायाम् अथवा अस्माकं मातृभाषायाम् आङ्ग्लभाषां विहाय? नीचरिन्द, नीचरिन्द तत् समीचीनमेव शब्दः। विघ्नभयेन, विघ्नभयेन इति पुनः किं रूपं तस्य? तृतीय एकवचनं। अतः अर्थः कः भवति? भयदिन्द, विघ्नद भयदिन्द, विघ्नभयदिन्द तत् पूर्णमेव शब्दं स्वीकुर्वन्तु। नीचरिन्द विघ्नद भयदिन्द न प्रारभ्यते, अर्थः कः? ಪ್ರಾರಂಭಿಸುವುದಿಲ್ಲ, ಪ್ರಾರಂಭಿಸಲ್ಪಡುವುದಿಲ್ಲ, ಪ್ರಾರಂಭಿಸುವುದಿಲ್ಲ ಕರ್ಮಣಿ ಪ್ರಾರಂಭಿಸಲ್ಪಡುವುದು ಸತ್ಯಂ ಸುಲಭಮಭೂತ್ ಅರ್ಥಃ। ನೀಚೈಃ ವಿಘ್ನಭಯೇನ ನ ಖಲು ಪ್ರಾರಭ್ಯತೆ। ಬನ್ನಿ ಸಂಸ್ಕೃತ ಕ್ಲಾಸಿಗೆ. ಅಯ್ಯೋ ನನಗೆ ಸಂಸ್ಕೃತ 3 ಕ್ಲಾಸಿಂದ ಬರಲ್ಲ ಕಣ್ರಿ,
ಅಯ್ಯೋ ಅವ್ರು ಹೇಳ್ಕೊಟ್ಟು ಬನ್ನಿ, ಅಯ್ಯೋ ಯಾರ ಕೈಲಾಗತ್ತೆ, ಕಲಿಯೋಕ್ಕಾಗದಿರ ಅವಮಾನ ಅಲ್ವೇನ್ರಿ? यदि तादृशाः जनाः लब्धाश्चेत् ते अस्माकं दृष्ट्या नीचाः नीचाः इति तेषाम् अवगमनं मास्तु अथवा तेषाम् अवगणनं मास्तु, तेषां भीतिरस्ति। विघ्नभयेन नीचाः किं कुर्वन्ति? कार्यस्य आरम्भमेव ते न कुर्वन्ति। द्वितीयः स्तरः अस्ति, ते मध्यस्तराः, ते मध्याः। कीदृशाः? विघ्नविहताः। रावणः रामेण हतः, रामः रावणं हतवान्। अर्जुनन बाणदिंद कर्णनु हतनादनु शब्दं वयं जानीमः। अतः प्रारभ्य इति शब्दः अस्ति, तद् लेबन्ताव्ययम्। विघ्नविहताः पुल्लिंग प्रथमा विभक्ति बहुवचनं। विरमन्ति लट्लकार प्रथम पुरुष बहुवचनं। मध्याः पुल्लिंग प्रथमा विभक्ति बहुवचनम् इत्यत्र मध्याः इत्युक्ते अर्थः कः कन्नड भाषायां सामान्यतः? मध्यमवर्ग, मध्यमस्तರದ पुरुषರು, मध्यमस्तರದ ಜನರು। विघ्नविहताः अर्थः कः? विघ्नविहतरादवरु इत्येव चिन्तनं कुर्मः। तत्र अधिकं कष्टं मास्तु। विरमन्ति, विरमन्ति नाम ते विश्रामं स्वीकुर्वन्ति। अयो न शक्यते। कदा? प्रारम्भं कृत्वा, संस्कृतं वा अहमपि आगच्छामि इति कृत्वा ते आगच्छन्ति कक्षां प्रति। सः एषः एतं तम् एतेन तेन इति अय्यो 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 किमपि अभूत् किल, कष्टं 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 त्यजामि इति ते मध्यस्तराः। अतः वाक्यं किं भवति? विघ्नविहताः मध्याः प्रारभ्य विरमन्ति, विरामं स्वीकुर्वन्ति। परन्तु तृतीयः कश्चन गणः अस्ति। ते कीदृशाः नाम? ते सर्वेपि उत्तमगुणाः, ते जनाः एव उत्तमगुणाः। महोदय अत्र संशयः अस्ति, उत्तमगुणान् न परित्यजन्ति इति भवति चेत् दोषः भवति वा न वा? यः कोऽपि वा वक्तुं शक्नोति। विघ्नैः पुनः पुनरपि प्रतिहन्यमानाः प्रारब्धम् उत्तमगुणान् न परित्यजन्ति इति अहं श्लोकं वदिष्यामि। एतद् दोषाय भवति वा अथवा समीचीनमस्ति वा श्लोकः, वाक्यं? समीचीनमस्ति? दोषः महोदय। दोषः किमर्थं दोषः? किमर्थम् इत्युक्ते प्रारब्धमुत्तमगुणा ते जनाः, तस्य जनाः इति कथयति भवति। अहं वदामि उत्तमगुणान् अहं न परित्यजामि इति। न परित्यजन्ति, ते न परित्यजन्ति जनाः इति अवधारणं कुर्वन्तु। प्रतिहन्यमानाः जनाः प्रारब्धमुत्तमगुणान् न परित्यजन्ति। अत्र प्रारब्धमुत्तमगुणा तत् ते मनुष्याणां तस्यां भवति। यदि न इति यदि स्थापयामि चेत् तद् दोषः भवति वा न वा? भवति। गुणान् न दोषः, गुणा न परित्यजन्ति, न परित्यजन्ति तत्र न अस्ति, गुणः न नास्ति। अत्र प्रायशः गुणान् इति द्वितीयाविभक्ति बहुवचनं भवति किल, परन्तु प्रतिहन्यमानाः इति प्रथमाविभक्ति बहुवचनम्। अतः प्रारब्धम् उत्तमगुणाः इत्येव यद्लिङ्गं यद्वचनं भवति चेत् तद् प्रथमाविभक्ति बहुवचनमेव भवितव्यं। समीचीनं भवति इति अभिप्रायः। तत्र दोषः नास्ति। इदानीम् अस्मिन् दिवसे मम पाठनस्य व्याकरणविषयः अयमेव अस्ति। पाठान्तराणि कथं भवन्ति, अन्यः पाठः इति कथं भवति इति अत्र चिन्तनम्। इदानीं चिन्तयन्तु, अत्र प्रतिहन्यमानाः इति शब्दः अस्ति। अहं वदामि प्रतिहन्यमानाः जनाः पुनः पुनरपि विघ्नैः प्रतिहन्यमानाः जनाः
प्रारब्धमुत्तमगुणान् न परित्यजन्ति समीचीनमस्ति इति अहं कथयामि चेत् तत्र दोषः भवितुम् अर्हति न अर्हति इति अहं वदामि। पाठान्तरेषु एवमेव भवति। यः कोऽपि वा कविः एवं भवति चेत् वरं भवति स्म किल इति कृत्वा सः किञ्चिदिव परिवर्तनं करोति, अतः स्वमनसि विचिन्त्य तथा लिखति। अतः अस्माकं बहुषु ग्रन्थेषु एतादृशाः बहवः विपर्ययाः व्यत्यासाः दृश्यन्ते। कदाचित् सः लेखकः दोषयुक्तदृष्ट्या सः लिखितवान् स्यात् प्रथमः, अथवा सः अज्ञात्वापि दोषं कर्तुं शक्नुयात्। अत्र विशेषः कथं ज्ञायते इत्युक्ते प्रारब्धम् इति अत्र शब्दः अस्ति। प्रारब्धमुत्तमगुणान् इति भवितुं न अर्हति। तत्र किं भवेत्? प्रारब्धान् उत्तमगुणान् इति भवेत्। कथमिति इति पुनः प्रश्नः भवेत्। मया पूर्वम् उक्तमस्ति, पुनः तदेव उच्यमानमस्ति, विचारः उच्यमानः अस्ति। कः विचारः? समाससन्दर्भे पूर्वपदं सामान्यसन्दर्भेषु पुनः वदामि, सामान्यसन्दर्भेषु समासस्य प्रथमं पदं प्रथमशब्दः किं भवति? प्रातिपदिकं भवति। रामस्य पुत्रः किं भवति? रामपुत्रः इत्येव भवति। शैलपुत्री इति भवति चेत् किं भवति? शैलस्य पुत्री इत्येव भवति। अस्तु वा? रामलक्ष्मणौ इति भवति चेत् रामः इति शब्दः राम इति भवति। रामश्च लक्ष्मणश्च रामलक्ष्मणौ इति भवति। द्वारका मास्तु, किमिति अय्यो राम, न स्मरामि, उदाहरणानि एव न स्मरामि अहम्। किमिति शङ्करसूनुः, शङ्करपुत्रः, शङ्करस्य पुत्रः। गुरुदक्षिणा, गुरवे दक्षिणा। चोरात् भीतः, चोरभीतः। उद्याने स्थितः, उद्यानस्थितः। सर्वत्रापि प्रथमं पदं किं भवति? प्रातिपदिकं भवति। कदा? सामान्यसन्दर्भेषु। इत्युक्ते असामान्याः अपि सन्दर्भाः भविष्यन्ति, सत्यम्। आङ्ग्लभाषायां किञ्चन प्रसिद्धा गाथा अस्ति काचित्, किमिति? फॉर एवरी एक्सेप्शन देयर इज ऑलवेज एन एक्सेप्शन इति। अतः सामान्य संदर्भेषु प्रथमः शब्दः, प्रथमं पदं तावत् प्रातिपदिकत्वं प्राप्नोति। अतः यदि अत्र प्रारब्धोत्तमगुणान् इति यदि छन्दोभङ्गः न भवति चेत् प्रारब्धोत्तमगुणान् इति भवति चेत् समीचीनं। परन्तु अत्र प्रारब्धम् इति नपुंसकलिङ्गः उक्तः अस्ति। एतद् द्वितीयाविभक्तौ भवति। प्रारब्धं कर्म। उत्तमगुणाः इत्युक्ते अत्र जनाः, उत्तमगुणाः जनाः पुनः पुनः अपि विघ्नैः प्रतिहन्यमानाः प्रारब्धं न परित्यजन्ति इति तत्र शब्दः। किञ्चिदिव अवगतमिति मन्ये। अवगतं वा केनापि वा? किमपि काम्प्लेक्स् रूपेण उक्तवान् वा? अतः एवं पाठान्तराणि बहुत्र लप्सन्ते एव। मया पूर्वम् उक्तमासीत् प्रारब्धम् उत्तमजनाः न परित्यजन्ति इति मया पठितमासीत्। तत्र प्रारब्धम् उत्तमगुणाः इत्यस्ति, तत्र छन्दोभङ्गः अपि नास्ति, विचारभङ्गः अपि नास्ति, समस्या अपि नास्ति। अस्तु अग्रे गच्छतु, चिन्ता नास्ति इति वक्तुं शक्यते।
अतः अस्माभिः एवं ग्रन्थेषु पाठान्तराणि दृश्यन्ते तदा तस्य लेखकस्य कृते अस्माकं कापि वा दुर्बुद्धिः मास्तु। परन्तु एतस्मिन् विषये अस्माकं सुभावना भवेत्। कस्मिन् विषये? नीचाः किं कुर्वन्ति? नीचैः विघ्नभयेन कार्यस्य आरम्भः एव न क्रियते। इदानीं किञ्चित् परिवर्तनाभ्यासं कुर्मः। नीचैः विघ्नभयेन कार्यम् इति अध्याहारं कृत्वा न प्रारभ्यते इति तत्र उक्तमस्ति। एतस्य वयं कर्तरि प्रयोगे परिवर्तनं कर्तुं शक्नुमः वा? नीचैः विघ्नभयेन न खलु कार्यं प्रारभ्यते इति तत्र अस्ति। एतस्य वयं नीचाः विघ्नभयस्य न प्रारभ्यस्य वा विघ्नभयेन एव वा? विघ्नभयस्य विघ्नभयेन नीचाः विघ्नभयस्य प्रारभ्यं न करोति। एव तत्र नीचाः विघ्नभयेन यथा अस्ति तथैव तिष्ठति, अथवा विघ्नभयादित्यपि कदाचित् भवति, विघ्नभयेन इत्येव चिन्तयामः। नीचाः विघ्नभयेन कार्यस्य आरम्भं न कुर्वन्ति अथवा कार्यस्य कार्यं न आरभन्ते। किमर्थम् आरभन्ते इति? नीचाः न आरभन्ते। अस्तु वा? एवं सुकररूपेण अवगमनम् अस्माकं प्रथमं सोपानं। सौलभ्येन अवगच्छामः, वयं सुखेन अवगच्छामः। अस्तु वा? इत्युक्ते ये नीचाः सन्ति ते किं कुर्वन्ति? अय्यय्यो कष्टं भवति, एतत् कर्म कर्तुम् अहं न शक्नोमि, त्यजामि इति ते त्यजन्ति। विघ्नभयेन ते कार्यस्य आरम्भमेव न कुर्वन्ति। परन्तु मध्ये केचन जनाः सन्ति तादृशाः, ते आरम्भं कुर्वन्ति, उत्साहरूपेण आरम्भं तु अवश्यं कुर्वन्त्येव। परन्तु यदा ते विघ्नैः विहताः, विघ्नैः पुनः तृतीया विभक्ति, विघ्नैः विहताः किं भवति? विघ्नविहताः इति भवन्ति, शब्दः भवति। तत्र पुनः विघ्नैः इति शब्दस्य प्रातिपदिकं किं? विघ्नविनाशक, विघ्नानां विनाशकः, विघ्ननिवारकः, विघ्नानां निवारकः, विघ्ननिवारकः, विघ्नानाम् ईशः किं भवति? विघ्न ईशः। समीचीनं वा विघ्न ईशः इति? विघ्नेशः। विघ्नेशः। तर्हि विघ्न ईशः कथम् इत्युक्ते समीचीनमेव, परन्तु तदितोपि समीकर्तुं शक्यते किल? यदि दोषाः खादितुं शक्नोम्यहं, यदि षष्ठं स्थापयन्ति चेत्, यदि मम शक्तिरस्ति चेत् तत्र को दोषः? पुनः एकम् अन्येकमपि स्थापयन्तु। अत्र विघ्नानाम् ईशः, विघ्न ईशः, तत्र अकारस्य इकारः परः अस्ति इति कारणेन तद् विघ्नेशः इति भवति। सूर्यस्य उदयः, सूर्य उदयः, सूर्य अकारस्य उकारः परः अस्ति इति कारणेन तद् ओकारं प्राप्नोति, सूर्योदयः। क्वचित् सन्धिः भवति, क्वचित् सन्धिः न भवति। अत्र विघ्नैः विहताः, विघ्नविहताः। मध्याः ते किं कुर्वन्ति? प्रारभ्य प्रारम्भं कुर्वन्ति, परन्तु मध्ये एव ते किं कुर्वन्ति? विरमन्ति, विरामं स्वीकुर्वन्ति। अय्य एतद् न शक्यते, त्यजतु इति कुर्वन्ति। किमपि अन्यद् वदन्नस्मि इति कृपया मा चिन्तयन्तु। पाणिनेः काले अपि प्रायः रम् आसीत् इति चिन्तयाम्यहम्। रम् इत्युक्ते तद् मद्यं। किमर्थम् इत्युक्ते अत्र विरमन्ति इत्यत्र यः धातुः अस्ति तद् रमु क्रीडायाम् इति धातुः। यदि रम् इति
सः धातुः एक एव अस्ति चेत् सः आत्मनेपदी, सः स्वस्मिन्नेव सुखे भवति। यदि येन केनापि साकम् इत्युक्ते उपसर्गेण साकं भवति चेत् तद् परस्मैपदित्वं प्राप्नोति। अतः रमु शब्दस्यैव विशेषः, अथवा रम् इति शब्दस्य व्युत्पत्तिरेव तथा अभूत् इति अहं चिन्तयामि। मनसे महत् सन्तोषं ददाति इति कारणेन रामः इति कथयामः, रमते इति। अतः अत्रापि मनोरमा इति सामान्यतः पत्न्याः विषये वदामः, मनोरमा इति। अतः रमु क्रीडायाम्, अतः रमुधातोः विशेषं जानीमः वयं। यदा सः एकाकी भवति धातुः विना उपसर्गः, तदा सः आत्मनेपदी भवति, तदा रमते इति भवति। गोविन्दः उद्याने रमते, आनन्देन रमते। यदि तत्र आकारः भवति चेत् गोविन्दः उद्याने आनन्देन आरमति अथवा विरमति इति तत्र व्यत्यासः भवति। अतः मध्याः विघ्नविहताः कार्यं प्रारभ्य ते मध्ये एव विरमन्ति। परन्तु केचन अन्यजनाः सन्ति, ते सर्वेपि उत्तमगुणाः जनाः, श्रेष्ठाः पुरुषाः। पुरुषाः इत्युक्ते तत्र स्त्रियः महिलाः अपि युक्ताः भवन्ति, तत्र चिन्ता मास्तु। विघ्नैः पुनः पुनरपि प्रतिहन्यमानाः, प्रति उपसर्गपूर्वक हन् धातोः शानच् प्रत्ययः। शानच् प्रत्ययः कस्य भवति नाम तत् आत्मनेपदी धातूनां भवति, नो चेत् कर्मणि सन्निवेशे कर्मणि सन्दर्भे तेषाम् उपयोगः भवति। अद्य समयः जातः, अग्रिमकक्षायां कर्मणि शानच् कथं भवति इति पुनः कथयामः। ते किं कुर्वन्ति नाम, ये उत्तमगुणाः जनाः सन्ति, ते पुनः पुनः मुहुर्मुहुः विघ्नैः प्रतिहन्यमानाः अपि, ते पुनः पुनः विघ्नैः प्रतिहन्यमानाः अपि प्रारब्धम् उत्तमकार्यं, प्रारब्धं श्रेष्ठं कार्यं, प्रारब्धम् अन्येभ्यः सुखकरं कार्यं न कदापि परित्यजन्ति। परि उपसर्गपूर्वक त्यज धातोः लट्लकार प्रथमपुरुष बहुवचनम्। एकं प्रश्नं पृष्ट्वा विरमामि, एकं प्रश्नं पृष्ट्वा रमे अहं विरमामि। किमिति? परित्यजन्ति इति लट्लकारस्य अस्ति। अन्य चतुर्षुषु अपि लकारेषु यः कोऽपि वा वदति चेत् अहम् आनन्देन रमे। कोऽपि वा कापि वा वदति वा परित्यजति अथवा परित्यजन्ति इत्यस्य अन्येषु लकारेषु, विशेषतया लृट्लकारः, लोट्लकारः, लङ्लकारः, विधिलिङ्लकारेषु च यः कोऽपि वा वक्तुं शक्नोति वा? आं महोदय। वदतु भगिनि। लट् मास्तु किम्? वदतु, चिन्ता नास्ति। त्यजति त्यजतः त्यजन्ति, त्यजसि त्यजथः त्यजथ। परियोजयतु। किं महोदय? परियोजयतु भगिनि। परियोजयतु, परि मा त्यजतु। परित्यजति परित्यजतः परित्यजन्ति, परित्यजसि परित्यजतः त्यजथ, परित्यजामि परित्यजावः परित्यजामः इति लट्लकारे। लृट्लकारे परित्यक्ष्यति परित्यक्ष्यतः परित्यक्ष्यन्ति, परित्यक्ष्यसि परित्यक्ष्यथः परित्यक्ष्यथ, परित्यक्ष्यामि परित्यक्ष्यावः परित्यक्ष्यामः इति लृट्लकारे। परित्यक्ष्या इति भवति वा परित्यक्षा इति भवति वा? परित्यक्षा। त्यक्षति भवति वा त्यक्ष्यति भवति वा? त्यक्ष्यति इति एव भवति महोदय इति चिन्तयामि। अग्रे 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 अग्रे
अग्रे लोट् लकार त्यजतु परित्यजतु परित्यजतां परित्यजन्तु परित्यज परित्यजतं परित्यजत परित्यजानि परित्यजाव परित्यजाम। इदानीं क्लेशः अस्ति। लङ् लकारः परि प्लस् अत्यजत् इति भवति। पर्यत्यजत् पर्यत्यजतां पर्यत्यजत् पर्यत्यजतां पर्यत्यजन्त पर्यत्यजन् पर्यत्यजाः अगच्छ परित्यजः पर्यत्यजः पर्यत्यजतं त्यजतं पर्यत्यजत पर्यत्यजं पर्यत्यजाव पर्यत्यजाम। अभवत् किल महोदय? अग्रे सम्यक्। अग्रे विधिङ्लकारः परित्यजेत् परित्यजेतां परित्यजेरन् परित्यजेयुः परित्यजेः परित्यजेः परित्यजेतं परित्यजेत परित्यजेयं परित्यजेव परित्यजेम। दोषाः स्युः। अतः मम उद्देशः कः नाम एवं प्रत्येकस्यापि विरमन्ति इति शब्दः अस्ति। तस्य प्रयोगं यदि आरम्भं कुर्मश्चेत् पञ्चस्वपि लकारेषु पञ्चस्वधिकरणेषु इति मन्त्रे भवति। पञ्चसु लकारेषु इति इदानीं तथा विचिन्त्य एवं प्रत्येकस्यापि यदि रूपं यदि वयं चिन्तयामश्चेत् संस्कृतम् अत्यन्तं सरलं सुलभमपि भविष्यति। कष्टं भवति आदौ, तत्र समस्या नास्ति, परन्तु वयं तु उत्तमगुणाः किल, पुनः पुनरपि प्रतिहन्यमानाः भवेम वयं, तथापि त्यजामः एव एवं कर्म कर्तुम्। अस्तु वा? अतः वयम् एतस्मिन् विषये पुनः अस्माकं जीवनस्य लक्ष्यमिति चिन्तयामः। संस्कृतम् अस्माभिः आरब्धं, वयं संस्कृतस्य आरब्धं कृतवन्तः, अस्माभिः संस्कृतस्य अध्ययनस्य आरम्भः कृतः अस्ति। अग्रे एतस्य अध्ययनम् अस्माकमेव दायित्वम् इति कथयन् अहम् अद्यतनीं कक्षां समापयितुमिच्छामि। यदि यत्र कुत्रापि वा दोषः सन्देहः कृपया पृच्छन्तु, नो चेत् विरमामि तावत् रमे तावत् रमामहे। ಪ್ರತಿಹಂತ ಅಂದ್ರೆ ವಿಘ್ನಗಳು ಬಂದಾಗ್ಯೂ ಅಂತ ಆಗ್ತದ? नैव, प्रतिहन्यमानः हन इत्युक्ते ಕೊಲ್ಲುವುದು इति अर्थः अस्ति। घात ಮಾಡುವುದು, ಗಾಯ ಮಾಡುವುದು ಇತ್ಯರ್ಥः। ಪ್ರತಿಯಾಗಿ ನಮಗೆ ವಿಘ್ನಗಳೆಲ್ಲವೂ ಕೂಡ ಮತ್ತೆ ಮತ್ತೆ ಗಾಯ ಮಾಡಿದರು, ನಮ್ಮನ್ನು ಮತ್ತೆ ಮತ್ತೆ ಹೊಡೆದರು, ನಾವು ವಿಘ್ನಗಳನ್ನು ಮತ್ತೆ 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 ಎದುರಿಸಿದರು ಇತ್ಯಸ್ಮಿನ್ ಅರ್ಥೆ ಭವತಿ। प्रतिहन्यमानः इति कर्मणि अस्ति इति कारणेन विघ्नಗಳಿಂದ ಮತ್ತೆ ಮತ್ತೆ ಹೊಡೆಯಲ್ಪಟ್ಟರು इति। प्रति इति अत्र उपसर्गः अस्ति किल? प्रति सामान्यतः एकस्य कृते तस्य किमिति रियाक्षनरी इति अर्थे प्रति इति भवति। क्रिया प्रतिक्रिया तथा। अतः अहमेकं कर्म कृतवान्, संस्कृतस्य अध्ययनस्य आरम्भं कृतवान्, संस्कृताध्ययनम् आरब्धवान्। मम समीपे पुस्तकमेव नास्ति, पुस्तकमस्ति, पुस्तकमेव नास्ति, किं करवाणि इति चिन्तितवान्। अस्तु, इदानीं न परित्यक्तव्यम् इति कारणेन अहम् अक्षरं गतवान् अथवा गणेशमहोदयस्य समीपं गतवान्, पुस्तकम् आनीतवान्। पुस्तकमानीय उद्घाटयामि, अक्षराणि दृश्यन्ते, परन्तु तस्य पठनं कथमित्येव न जानामि। किं करोमि, कष्टं त्यजामि इति मध्याः कुर्वन्ति। परन्तु वयम् उत्तमजनाः एतस्य पठनं कथं, पुनः कस्मैचित् दूरवाणीं कृत्वा कमपि पृष्ट्वा एवमस्ति, एतस्य पठनं कथं भवति, एतस्य अर्थः कथं भवति, एतस्य रूपं कथं भवति इति सर्वमपि विचारयन्ति ते।
तथा प्रतिहन्यमानः इत्युक्ते एतत् करणेन अन्यत् किमपि कापि समस्या उद्भवति, एतस्य परिहारेण अन्या कापि समस्या उद्भवति तथा ಅದಕ್ಕೆ ಪ್ರತಿಯಾಗಿ ಮತ್ತೊಂದು ಹುಟ್ಟಿಕೊಳ್ಳುವುದು, ಪ್ರತಿಯಾಗಿ ಮತ್ತೆ ಮತ್ತೆ ತೊಂದರೆ ಕೊಡಲ್ಪಟ್ಟರೂ ಕೂಡ ಇತ್ಯಸ್ಮಿನ್ ಅರ್ಥೆ ತತ್ರ ಭಾವಃ. ಧನ್ಯವಾದ ಮಹೋದಯ. ಅಸ್ತು, ಅಗ್ರೆ. नास्ति चेत् विरमामः. अस्तु.